तं प्रोक्त्य देवी सूक्तम्। नमो दिव्ये महादिव्ये शिवाय सततं नमः। नमः प्रकृत्यै भद्राय नियतापन्ता शन्ताम्। रौद्राय नमो नित्याय गौरे धात्र्यै नमो नमः। ज्योत्स्नाय चेन्दुरूपिण्यै सुखाय सततं नमः। कल्याणाय पन्तां वृद्धे शीर्षे कुर्मो नमो नमः। नैऋत्यं भूभृतां लक्ष्मै सर्वाण्यै ते नमो नमः। दुर्गाय दुर्गापाराय साराय सर्वकारिणे ख्यातये तथैव कृष्णाय धूर्माय सतं नमः। अतिसौम्यातिरौद्राय नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठाय दिव्ये कीर्तये नमो नमः। या देवी सर्वभूतेषु विष्णुमायिते शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिद्यते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सदारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इंद्राणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्य व्याप्ति दिव्यै नमो नमः। चितिरूपेण या कृतस्तन्मेतद्व्यापस्थिता जगत् नमस्तस्यै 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 नमो नमः। अस्तुतासुरे त्वमभीष्टा संश्रया तथा सुरेन्द्रेण दिनेषु सेविता
करोतु शानः शुभे तुरेश्वरि शुभानि भद्राणि हन्तु चापदः या साम्प्रतं चोद्दत्यतापितेरस्माभिरिसा च सुरनमस्यते या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः इति तान्त्रोक्तदेवी सूक्तं सम्पूर्णम्।